ఈ ఛానల్ను సబ్స్క్రైబ్ చేసుకోవడానికి సబ్స్క్రైబ్ బటన్ ప్రెస్ చేయండి. పక్కనున్న బెల్ ఐకాన్ను క్లిక్ చేయండి. श्रीनाथे जानकीनाथे अभेद परमात्मनि तथापि मम सर्वस्व रामा कमललोचन। ॐ श्रीरामचन्द्राय नमः। वर्णानामर्थसङ्घानां रसानां छन्दसामपि मङ्गलानां च कर्तारो वन्दे वाणि विनायकौ। भवानी शङ्करौ वन्दे श्रद्धा विश्वासरूपिणौ। याभ्यां विना न पश्यन्ति सिद्धस्वान्तस्तमीश्वरम्। वन्दे बोधमयं नित्यं गुरुं शङ्कररूपिणम्। यमाश्रितो हि वक्रोऽपि चन्द्रः सर्वत्र वन्द्यते। सीतारामगुणग्राम पुण्यारण्यविहारिणौ। वन्दे विशुद्धविज्ञानौ कवीश्वर कपीश्वरौ। उद्भवस्थितिसंहार कारिणीं क्लेशहारिणीं सर्वश्रेयस्करीं सीतां नतोऽहं रामवल्लभाम्। यन्मायावशवर्ति विश्वमखिलं ब्रह्मादिदेवासुराः। यत्सत्त्वादमृषैव भाति सकलं रज्जौ यथा हेद्रमा। यत्पादप्लवमेव भाति भवाम्भोधे स्थितिर्षावताम्। वन्देऽहं तमशेषकारणपरं रामाख्यमीशं हरिम्। प्रसन्नतां ज्ञानगताभिषेकतः सदानमम्लौ वनवासदुःखतः। मुखाम्बुजश्रीरघुनन्दनस्य मे सदास्तु सा मञ्जुलमङ्गलप्रदा। नीलाम्बुजश्यामलकोमलाङ्गम् सीतासमारोपितवामभागम्। पाणौ महासायकचारुचापम् नमामि रामं रघुवंशनाथम्। मूलं धर्मतरोर्विवेकजलधे पूर्णेन्दुमानन्ददम्। वैराग्याम्बुजभास्करं जगदनं द्वान्तावहं चापहम्। मोहाम्भोधरपुञ्जपाटनविधौ हे सम्भवं शङ्करम्। वन्दे ब्रह्मकुले कलङ्कशमनं श्रीरामभूपप्रियम्। सान्द्रानन्दपयोधसौभगतनुं पीताम्बरं सुन्दरम्। पाणौ बाणशरासनं कटिलसतूणीरभारं वरम्। राजीवायतलोचनं घृतजटाजूटेन संशोभितं।
सीतालक्ष्मणसंयुतं पथिगतं रामाभिरामं भजे। कुन्देन्दीवरसुन्दरावतिबलौ विज्ञानधामावुभौ शोभाढ्यौ वरधन्विनौ श्रुतिनुतौ गोविप्रवृन्दप्रियौ मायामानुषरूपिणौ रघुवरौ सद्धर्मवन्तौ हितौ सीतान्वेषणतत्परौ पथिगतौ भक्तिप्रदौ तौ विनः ब्रह्माम्भोधिसमुद्भवम् कलिमलप्रध्वंसनं चाव्ययम् श्रीमच्छम्भुमुखेन्दुसुन्दरवरे संशोभितं सर्वदा संसारामयभेषजम् सुमधुरं श्रीजानकी जीवनम् धन्यास्ते कृतिनः पिबन्ति सततम् श्रीरामनामामृतम् शान्तम् शाश्वतमप्रमेयमनघम् निर्वाणशान्तिप्रदम् ब्रह्माशम्भुफणीन्द्रसेव्यमनिशम् वेदान्तवेद्यम् विभुम् रामाख्यम् जगदीश्वरम् सुरगुरुम् मायामनुष्यम् हरिम् वन्देऽहम् करुणाकरम् रघुवरम् भूपालचूडामणिम् केकीकण्ठाभनीलम् सुरवरविलसद्विप्रपादाब्जचिह्नम् शोभाढ्यम् पीतवस्त्रम् सरसिजनयनम् सर्वदा सुप्रसन्नम् पाणौ नाराचचापम् कपिनिकरयुतम् बन्धुना सेव्यमानम् नौमीड्यम् जानकीशम् रघुवरमनिशम् पुष्पकारूढरामम् आर्तानामार्तिहन्तारम् भीतानाम् भयनाशनम् द्विषताम् कालदण्डम् तम् रामचन्द्रम् नमाम्यहम् श्रीराघवम् दशरथात्मजमप्रमेयम् सीतापतिम् रघुकुलान्वयरत्नदीपम् आजानुबाहुमरविन्ददलायताक्षम् रामम् निशाचरविनाशकरम् नमामि वैदेही सहितम् सुरद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम् अग्रे वाचयति प्रभञ्जनसुते तत्त्वम् मुनीन्द्रैः परम् व्याख्यान्तम् भरतादिभिः परिवृतम् रामम् भजे श्यामलम्।